श्रीलक्ष्मीनारायणकवचं श्रीगणेशाय नमः। श्रीभैरव उवाच अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मालोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यतेजोनिधिर्देवी चन्द्रर्मास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादशाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणान्देश्च किं वक्ष्येऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम् पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम् ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मीविष्णुः समन्ततः हसौः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मीदामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मीत्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मीजनार्दनः नारायणाय बाहू मे पातु लक्ष्मीगदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः अं आं इं ईं पातु वक्षो ॐ लक्ष्मीत्रिपुरेश्वरः उं ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मीगरुडध्वजः ल्रीं ल्रीं ऐं ऐं पातु पृष्ठं हसौ लक्ष्मीनृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मीविष्टरस्रवः कं खं गं घं गुदं पातु श्रीलक्ष्मीकैटभान्तकः चं छं जं झं पातु शिश्नं लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मीजगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मीचतुर्भुजः यं रं लं वं पातु जङ्घे हसौः लक्ष्मीगदाधरः शं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत् लं क्षः पातु सदा पातु मूलं लक्ष्मीसहस्रपात् गं ञं णं नं मं मे पातु लक्ष्मीसह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः
अनन्तः पात्वधो नित्य मूर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणप्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात् सायं निषादौ नरसिंहकः सङ्कर्षणोर्धरात्रेव्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौर रिपुतः पायाच्च मां केशवः ह्रीं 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 हा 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 हसौः हस हसौः वह्नेर्वतान् माधवः ह्रीं ह्रीं जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 सा सा साललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्चरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशावारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येल् लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेन्मोक्षं ससाधकः गन्धाष्टकेन विलिखेद् द्रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बाध्नीयान् कण्ठदेशे लभेत्पुत्रांश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मीविष्णुः समन्ततः हसौः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मीदामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मीत्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मीजनार्दनः नारायणाय बाहू मे पातु लक्ष्मीगदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः अं आं इं ईं पातु वक्षो ॐ लक्ष्मीत्रिपुरेश्वरः उं ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मीगरुडध्वजः ल्रीं ल्रीं ऐं ऐं पातु पृष्ठं हसौ लक्ष्मीनृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मीविष्टरस्रवः
कं खं गं घं गुदं पातु श्रीलक्ष्मीकैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसौः लक्ष्मी गदाधरः। शं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत्। लं क्षः पातु सदा पातु मूलं लक्ष्मीसहस्रपात्। गं ञं णं नं मं मे पातु लक्ष्मीसह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः। अनन्तः पात्वधो नित्य मूर्ध्वे ब्रह्मावताच्च मां। दशदिक्षु सदा पातु लक्ष्मीनारायणप्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रेव्यात् प्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौर रिपुतः पायाच्च मां केशवः। ह्रीं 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 हा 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 हसौः हस हसौः वह्निर्वतान् माधवः। ह्रीं ह्रीं जलपर्वताग्निभयतः पायादनन्तो विभुः। श्रीं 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 सा सा साललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्चरकाभिधं। लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं। सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं। लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं। मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां। दशावारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येल् लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं। स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः। आनन्दपूरितस्तूर्णं लभेन्मोक्षं ससाधकः। गन्धाष्टकेन विलिखेद् द्रवौ भूर्जे जपन्मनुं। पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना। सा बाध्नीयान् कण्ठदेशे लभेत्पुत्रांश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन्। वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती। विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम्। अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने।
महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मीविष्णुः समन्ततः। हसौः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मीदामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मीत्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मीजनार्दनः। नारायणाय बाहू मे पातु लक्ष्मीगदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः। आं इं ईं पातु वक्षो ॐ लक्ष्मीत्रिपुरेश्वरः। ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मीगरुडध्वजः। ल्रीं ल्रीं ऐं पातु पृष्ठं हसौ लक्ष्मीनृसिंहकः। ॐ औं अः पातु नाभिं ह्रीं लक्ष्मीविष्टरस्रवः। कं खं गं घं गुदं पातु श्रीलक्ष्मीकैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मीजगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मीचतुर्भुजः। यं रं लं वं पातु जङ्घे हसौः लक्ष्मीगदाधरः। शं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत्। लं क्षः पातु सदा पातु मूलं लक्ष्मीसहस्रपात्। गं ञं णं नं मं मे पातु लक्ष्मीसह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः। अनन्तः पात्वधो नित्य मूर्ध्वे ब्रह्मावताच्च मां। दशदिक्षु सदा पातु लक्ष्मीनारायणप्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं हसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ रणराजचौर रिपुतः पायाच्च मां केशवः। ह्रीं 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 हा हसौः हसौः वह्नेर्वतान् माधवः। ह्रीं ह्रीं जलपर्वताग्निभयतः पायादनन्तो विभुः। श्रीं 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 सा ललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्चरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशावारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येल्
लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेन्मोक्षं ससाधकः गन्धाष्टकेन विलिखेद् द्रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बाध्नीयान् कण्ठदेशे लभेत्पुत्रांश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्यपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसौः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मीदामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मीत्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मीजनार्दनः नारायणाय बाहू मे पातु लक्ष्मीगदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः आं इं ईं पातु वक्षो ॐ लक्ष्मीत्रिपुरेश्वरः ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मीगरुडध्वजः ल्रीं ल्रीं ऐं ऐं पातु पृष्ठं हसौ लक्ष्मीनृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मीविष्टरस्रवः कं खं गं घं गुदं पातु श्रीलक्ष्मीकैटभान्तकः चं छं जं झं पातु शिश्नं लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मीजगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मीचतुर्भुजः यं रं लं वं पातु जङ्घे हसौः लक्ष्मीगदाधरः शं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत् लं क्षः पातु सदा पातु मूलं लक्ष्मीसहस्रपात् गं यं णं नं मं मे पातु लक्ष्मीसह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पात्वधो नित्य मूर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणप्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः
दामोदरोऽवतात् सायं निषादौ नरसिंहकः सङ्कर्षणोर्धरात्रेव्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौर रिपुतः पायाच्च मां केशवः ह्रीं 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 हा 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 हसौः हस हसौः वह्नेर्वतान् माधवः ह्रीं ह्रीं जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 सा सा साललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्चरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशावारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येल् लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेन्मोक्षं ससाधकः गन्धाष्टकेन विलिखेद् द्रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बाध्नीयान् कण्ठदेशे लभेत्पुत्रांश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मीविष्णुः समन्ततः हसौः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मीदामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मीत्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मीजनार्दनः नारायणाय बाहू मे पातु लक्ष्मीगदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः अं आं इं ईं पातु वक्षो ॐ लक्ष्मीत्रिपुरेश्वरः उं ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मीगरुडध्वजः ल्रीं ल्रीं ऐं ऐं पातु पृष्ठं हसौ लक्ष्मीनृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मीविष्टरस्रवः कं खं गं घं गुदं पातु श्रीलक्ष्मीकैटभान्तकः चं छं जं झं पातु शिष्णं लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः
तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसौः लक्ष्मी गदाधरः। शं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत्। लं क्षः पातु सदा पातु मूलं लक्ष्मी सहस्रपात्। गं ञं णं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः। अनन्तः पात्वधो नित्य मूर्ध्वे ब्रह्मावताच्च मां। दशदिक्षु सदा पातु लक्ष्मीनारायणप्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रेव्यात् प्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं हसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौर रिपुतः पायाच्च मां केशवः। ह्रीं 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 हा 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 हसौः हस हसौः वह्निर्वतान् माधवः। ह्रीं ह्रीं जलपर्वताग्निभयतः पायादनन्तो विभुः। श्रीं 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 सा सा साललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्चरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशावारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येल् लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेन्मोक्षं ससाधकः गन्धाष्टकेन विलिखेद् द्रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बाध्नीयान् कण्ठदेशे लभेत्पुत्रांश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्यपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्।